नमस्कारः, सुप्रभातम्। अद्यतनी वार्ताः। ओडिशाप्रदेशे 86,700 अध्यापकानाम् आवेदनप्रक्रिया आरब्धा अस्ति। ओडिशा राज्यचयनमण्डलेन बेसरकारी महाविद्यालयेषु नियुक्तिः भविष्यति। मालदीव सर्वकारेण परिचालितेन भारतविरोधी अभियानेन मालदीव देशस्य स्थानीयजनाः विविधं कष्टम् अनुभवन्ति। पाकिस्तान बेलूचिस्थानस्य गवादर बन्दरस्य उपरि अज्ञात अस्त्रधारिणः आक्रमणं कृतवन्तः। 8 आतङ्कवादिनः मृताः सन्ति। राज्ये सर्वत्र प्रचण्डवृष्टिः प्रचलति। कालात् राज्यस्य अधिकांशजिल्लासु लघुतः मध्यमपर्यन्तं वर्षा प्रचलति। प्रौद्योगिक्याः सहायेन तीव्रगत्या विकसितविश्वस्य कार्बन् उत्सर्जनं मानव अस्तित्वस्य कृते गम्भीरं विपत्ति भवति। लोकसभा निर्वाचनस्य प्रथमचरणस्य अधिसूचना प्रकाशिता अस्ति। अद्यतः नामाङ्कनं ग्रहणं भवति। दक्षिणभारतस्य चलच्चित्रनायिका अरुन्धत्याः चिकित्सायां धनं नासीत्, अतः परिवारः आर्थिकसहायं याचितवान्। केन्द्रसर्वकारेण सर्वोच्चन्यायालयम् उक्तं यत् अवैधरूपेण रोहिङ्गिया मुस्लिं प्रवासिनः भारते स्थातुम् अधिकारः नास्ति। आगामी वित्तवर्षे केन्द्रसर्वकारेण 50 नूतनम् अमृतभारत रेलयानं सञ्चालयितुं योजना कृता अस्ति। ढेङ्कानालस्य कपिलासवने गजानाम् आतङ्कः। गजेन ध्वस्तस्य गृहस्य भित्तेः अधः मर्दितः सन् 7 वर्षीयः बालकः मृतः। खोर्दा जिल्लायाः बाणपुर आरक्षिस्थानकं निकषा एटीएम कार्ड परिवर्तनं कृत्वा सहस्राधिकं रूप्यकाणि एकः भ्रष्टाचारी अपहृतवान्। यूक्रेन राष्ट्रपतिः भारतस्य निरन्तरं मानवीयसहायतायाः प्रशंसा करोति। ह्यः भारतस्य प्रधानमन्त्रिणा सह यूक्रेन राष्ट्रपतिः वार्तालापं कृतवान्। प्रधानमन्त्रिणः भूटान यात्रा जलवायुदुर्गतेः कारणात् स्थगितम् अस्ति। एतत् विदेशमन्त्रालयेन सूचितम् अस्ति। IPL क्रीडायाः 17तमं संस्करणं शुक्रवासरात् आरभ्यते। उद्घाटनक्रीडा चेन्नई बेङ्गलूरु दलयोर्मध्ये भविष्यति। अमेरिकादेशे भारतीयछात्रस्य अपहरणम्। यदि भुक्तिं न कुर्वन्ति तर्हि वृक्कं विक्रेतुम् अपहरणकर्तारः चेतावनी प्रदत्ताः। इति वार्ताः। धन्यवादः। जयतु भारतम्, जयतु संस्कृतम्।